जनोऽयं सन्तप्तो जननि भवचण्डांशुकिरणैः अलब्ध्वैकं शीतं कणमपि परज्ञानपयसः तमो मार्गे पान्थस्तव झटिति कामाक्षि शिशिरां पदाम्भोजच्छायां परमशिवजाये मृगयते जयत्यम्बः श्रीमन्नखकिरणचीनांशुकमयं वितानं बिभ्राणे सुरमकुटसङ्घट्टमसृणे निजारुण्यक्षौमास्तरणवति कामाक्षि सुलभा बुधैः संविन्नारी तव चरणमाणिक्यभवने प्रतीमः कामाक्षि स्फुरिततरुणादित्यकिरण श्रियो मूलद्रव्यं तव चरणमद्रीन्द्रतनये सुरेन्द्राशामापूरयति यदसौ ध्वान्तमखिलं धुनीते दिग्भागानपि च महसा पाटलयते महाभाष्यव्याख्यापटुशयनमारोपयति वा स्मरव्यापारेष्या पिशुननिटिलङ्कारयति वा द्विरेफाणा मध्यासयति सततं वाधिवसतिं प्रणम्रान् कामाक्ष्याः पदनलिनमाहात्म्यगरिमा विवेकाम्भस्त्रोतस्तनपनपरिपाटी शिशिरिते समीभूते शास्त्रस्मरणहलसङ्घर्षणवशात् सताञ्चेतः क्षेत्रे वपति तव कामाक्षि चरणः महासंवित्सत्यप्रकरवरबीजङ्गिरिसुते दधानो मन्दारस्तबकपरिपाटीन्नखरुचा वहन् दीप्तां शोणाङ्गुलिपटलचाम्पेयकलिकाम् अशोकोल्लासन्नः प्रचरयतु कामाक्षि चरणो विकासी वासन्तः समय इव ते शर्वदयिते नखांशु प्राचुर्यप्रसृमरमरालालिधवलः स्फुरन्मञ्जीरोद्यन्मरकतमः शैवलयुतः भवत्याः कामाक्षि स्फुटचरणबाटल्य कपटः नदशोणाभिख्यो नगपति तनूजे विजयते धुनानं पङ्कौघं परमसुलभं कण्टककुलैर्विकासव्यासङ्गं विदधः पराधीनमनिशं नखेन्दुज्योत्स्नाभिर्विशदरुचि कामाक्षि नितराम् असामान्यं मन्ये सरसिजमिदन्ते पदयुगं करीन्द्राय द्रुह्यति अलसगति लीलासु विमलैर्पयोजैर्मात्सर्यं प्रकटयति कामं कलयते पदाम्भोजद्वन्द्वं तव तदपि कामाक्षि हृदयं मुनीनां शान्तानां कथमनिशमस्मै स्पृहयते निरस्ता शोणिम्ना चरणकिरणानां तव शिवे समिन्धाना सन्ध्या रुचिरचल राजन्यतनये असामर्थ्यादेनं परिभवितुमेतत्समरुचां सरोजानां जाने मुकुलयति शोभां प्रतिदिनम् उपादिक्षद्दाक्ष्यं तव चरणनामा गुरुरसौ मरालानां शङ्के मसृणगतिलालित्यसरणौ अतस्ते निस्तन्द्रं नियतममुना सख्यपदवीं प्रपन्नं पाथोजं प्रतिदधि कामाक्षि कुतुकं दधानैः संसर्गं प्रकृतिमलिनैर्षट्पदकुलैः द्विजाधीशश्लाघाविधिषु विदधद्भिर्मुकुलतां रजोमिश्रैः पद्मैर्नियतमपि कामाक्षिपदयोः विरोधस्ते युक्तो विषमशरवैरिप्रियतमे कवित्वश्रीमिश्रीकरणनिपुणौ रक्षणचणौ विपन्नानां श्रीमन्नलिनमसृणौ शोणकिरणौ मुनीन्द्राणामन्तःकरणशरणौ मन्दसरणौ मनोज्ञौ कामाक्ष्या दुरितहरणौ नौमि चरणौ परस्मात् सर्वस्मादपि च परयोर्मुक्तिकरयोः नखश्रीभिर्ज्योत्स्नाकलिततुलयोस्ताम्रतलयोः निलीये कामाक्ष्या निगमनुतयोर्नाकिनतयोः निरस्तप्रोन्मीलन्नलिनमदयोरेव पदयोः स्वभावादन्योन्यं किसलयमपीदन्तव पदं मृदिम्ना शोणिम्ना भगवति दधाते सदृशतां वने पूर्वस्येच्छा सततमवने किन्तु जगतां परस्येथं भेतस्फुरति हृदि कामाक्षि सुधियाम्।